सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। संवर्तको मन्येरनिलो धरणीधरः। सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जन्मरुनारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्युतिः। सिद्धार्थ सिद्धसङ्कल्पः सिद्धिरः सिद्धिसाधनः। वृषा हि ऋषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः। ओजस्तेजो द्विजिधरः प्रकाशात्मा प्रतापनः। वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशुर्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधम् जगतस्येतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नरः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृत्युमावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रयुगन्तयुत। इष्टो विशिष्टशिष्टेश्च शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतप्रतितप्राणः प्राणदो वासुवानुजः। अपान्विधिरधिष्ठानमप्रमत्तप्रतिष्ठितः। स्कन्दस्कन्दधरो धूर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरशौरिर्गणेश्वरः। अनुकूलशतावर्तः पद्मी पद्मनिवेक्षणः। पद्मनाभो रविन्दाक्षः पद्मगर्भशरीरभृत। महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलशरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिज्ञयः। निक्षरो रोहितो मार्गो हेतुर्नामोदरः सः। महीधरो महाभागो वेगवानमिताशनः। उद्भवक्षोभणो देवः श्रीधर्मः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहा। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परब्धि परमस्पष्टः तुष्टः पुष्टशुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवक्रतुः। हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुभदोक्षिजः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थानं प्रमाणं बीजमव्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्तविष्टो भूर्धर्मयोगो महामखः। नक्षत्रणे निर्नक्षत्रे क्षमक्षामः समीहनः। यज्ञयुज्यो महेजश्च क्रतुसत्रं सतां गतिः। सर्वदर्शी भूतात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुपदः सूक्ष्मः सुघोषः सुपदः सुरद। मनोहरो जितक्रोधो वीरबाहुर्विदारुणः। स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृतः। वत्सलो वत्सलो वत्से रत्नगर्भो नरेश्वरः। धर्मगुप्धर्मकृद्धर्मे सदसक्षरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। भवस्तिदेवि सत्त्वस्तः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः। शरीरभूतबुद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपो मृतमः सोमः पुरुषत्तमः। विनयो जय सत्यसन्धो दाशारः सात्वतां पतिः। जीवो विनयता साक्षी मुकुन्दो वितविक्रमः। अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः। अजो महारस्वाभाव्यो मितामित्रप्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशङ्खकृतान्तकृत महावराहो गोविन्दः सुषेण कनकाङ्गने गुह्यो गहनो मुक्तशक्रगदाधरः मेधास्वाङ्गो हितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशो दारुणो द्रविणप्रदः दिवस्पृक् सर्वद्रव्यासो वाचस्पतिरयोनिजः दिशामासामगः साम निर्वाणम् भेषजम् विषम सन्न्यासकृच्छमः निष्ठा शान्तिपरायणः शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः मोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरश्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्यनिर्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरणीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मादर्शतः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो गतिरथः प्रद्युम्नो वितविक्रमः कालने मिलिहावीरः शौरेशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपादः कामी कान्तकृतागमः अनिर्देश्य पुरविष्णुर्वीरो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः सव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्यतरो वसुनेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासश्रियामुनः भूतावासो वासुदेवः सर्वासु निरयो नरः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्वित्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एकोनैकः समः किं यत्तत्पदनमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गजे वीरः विषमशून्यो धृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृव सुमेधा मेधयो धन्य सत्यमेधाधराधरः तेजोरुषो द्विधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहो चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपाद समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभस्रोचनः अर्को वाजसनशृङ्गे जयन्तः सर्वविद्यै सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निरः अमृताशो मृतोपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुहृदसिद्धः शत्रुजिश्चत्रुदापनः न्यग्रोधो दुम्बरोऽश्वत्थश्चानूराग्निशोधनः सहस्रार्ये सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिर्नभोचिन्त्यो भयकृद्भयनाशनः अनुरुग्रहकृशः सूरो वृणभृन्निर्गुणो महान् अकृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारवृत्कथितो योगी योगेशः सर्वकामदः आश्रमाश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता नमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाघोरप्रियपृथ्वीतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकयोग्रजः अनिर्विण्णः सदामर्षे लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्ति नः स्वस्ति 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 भुक् स्वस्ति दक्षिणः अरौधः कुण्डली चक्रे विक्रमयोजितशासनः शब्दादिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भो लक्ष्मी सुवीरो रुचिराङ्गरः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः उर्ध्वगसत्पदाचारप्राणुरप्रणवप्रणः रमाणम् प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्ममृत्युजराजितः पूर्ववस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञभृद्यज्ञी यज्ञभृग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादेव च आत्मयोनि स्वयं जातो वैधानः सामगायनः देवकी नन्दनस्रष्टा यदेशः पापनाशनः शङ्खबृह्णन्दके चक्रे शारङ्धन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरण।